येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीम् अस्माकं यदा शेषषष्ठी इति प्रतिपादनम् अभवत्, तदनन्तरं वयं कारकषष्ठीविषयेपि चर्चा आरब्धा अस्माकं। कारकषष्ठीविषये वयं दृष्टवन्तः, दिवः तदर्थस्य, अनन्तरं व्यवहृपणोः समर्थयोः इत्यादि सूत्राणि वयं दृष्टवन्तः। तत्रापि कर्मणि तत्र षष्ठीविधानमस्ति। तदनन्तरम् इदानीं वयम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति, एतत् किञ्चित् महत्त्वपूर्णम्, अत्यन्तं महत्त्वपूर्णं सूत्रमस्ति, कर्तृकर्मणोः कृति इति सूत्रम्। कर्तृकर्मणोः कृति। कर्तृकर्मणोः कृति इति तत्र सूत्रं द्विपदं सूत्रमस्ति। कर्तृकर्मणोः अनन्तरं कृति इति द्विपदं सूत्रम्। कर्ता च कर्म च कर्तृकर्मणि तयोः इति कर्तृकर्मणोः इति तस्य विग्रहवाक्यमस्ति। कर्ता च कर्म च कर्तृकर्मणि तयोः इति कर्तृकर्मणोः। कर्तृकर्मणोः इति षष्ठी सप्तमी द्विवचनं तयोः इति अस्ति। तत्र कर्तृकर्मणोः स्थाने इति अस्ति खलु, षष्ठी अस्ति, षष्ठी अस्ति, तत्र षष्ठी द्विवचनं। कृति इति कर्तृकर्मणोः कृति इति सप्तमी एकवचनं। कृति इति सप्तमी एकवचनं। तत्र कर्तृकर्मणोः षष्ट्यन्तं, कृति इति सप्तम्यन्तम्, एवं द्विपदं सूत्रम्। षष्ठी इति अनुवर्तते। षष्ठी शेषे इति सूत्रात् षष्ठी इति अत्र अनुवर्तते। तत्र एवमस्ति, तत्र नियमः एवमस्ति, कृत्प्रत्ययानां योगे कृद्योगे कृत्प्रयोगे इति अर्थः। कृति इत्युक्ते कृत्प्रत्ययान्तशब्दानां प्रत्ययग्रहणेन तदन्तग्रहणम् इति नियमः। प्रत्ययग्रहणेन तदन्तग्रहणम् इति नियमानुसारं तत्र किं भवति, तत्र कृति इत्युक्ते कृत्प्रत्ययान्तशब्दैः शब्दानां योगे इति अर्थः स्वीकरणीयः। कृति इति कृत्प्रयोगे कृद्योगे, कृद्योगे इति अस्ति। कृद्योगे इत्युक्ते कृदन्तशब्दानां योगे इति अर्थः। कर्तरि कर्मणि च षष्ठी विभक्तिः भवति इति उक्तम्। तत्र कस्मिन्नपि वाक्ये कृत्प्रत्ययान्तशब्दः भवति, तद्योगे किं भवति, कर्तरि करणे च, कर्तरि कर्मणि च, कर्तृर्थे अनन्तरं करणार्थे कर्मार्थे च तत्र किं भवति, षष्ठी विभक्ति भवति इति तस्य आशयः। कारकषष्ठी अस्ति, एषापि कारकषष्ठी अस्ति। कृद्योगे कृत् शब्दस्य अर्थः कृत् प्रत्ययः। कृत् प्रत्ययेन किं गृहीतव्यं, प्रत्ययग्रहणे तदन्तग्रहणम् इति गृहीतव्यमस्ति। प्रत्ययग्रहणे तदन्तग्रहणम् इति गृहीतव्यं तत्र। तर्हि कृदन्तप्रत्ययानां योगे इत्यर्थः तत्र भवति।
कृदन्तप्रत्ययानां योगे इति तस्य आशयः। तर्हि एवं सूत्रार्थः तु स्पष्टः जातः। पश्यतु, कर्तृकर्मणोः कृति इति सूत्रं, कर्तृकर्मणोः कृति कृद्योगे कर्तरि कर्मणि च षष्ठी स्यात् इति उक्तं। तत् सूत्रार्थः स्पष्टः। कृत्प्रत्यये प्रयुज्यमाने सति इत्यर्थः। कृति इत्युक्ते सति सप्तमी, कृति इति कृत्प्रत्यये प्रयुज्यमाने सति इति सति सप्तमी अस्ति कृति इति। फलितमाह तत्र कृद्योगे अर्थात् सूत्रस्य फलितांशः एषः कृद्योगे कर्तरि कर्मणि च षष्ठी स्यादिति। तत्र कर्तरि उदाहरति कृष्णस्य कृतिरिति। वयं किञ्चित् अत्र पश्यामः, तदनन्तरं तत्र आगच्छामः। तत्र पश्यतु, यदा तत्र उदाहरणद्वयं किञ्चित् भिन्नमस्ति, तद्वयं पश्यामः। प्रथमं कृष्णस्य गमनम् इति एकम् उदाहरणम् अत्र अस्ति। श्लोकस्य पाठकः इति द्वितीयम् उदाहरणम् अत्र अस्ति। अत्र पश्यतु, अत्र गमनम् इति तत्र गमधातोः तत्र रूपमस्ति। अनन्तरं श्लोकस्य अत्र पाठकः इति द्वितीयं रूपमस्ति इति तत्र पश्यामः। वयं तत्र कथम् एतस्य नियमः कथमस्ति इति एकं सर्वं पश्यामः। एतत् प्रतिपादितं मया। कर्तृकर्मणोः कृति कृद्योगे कर्तरि कर्मणि च षष्ठी स्यात्। प्रायः भावकृत् प्रत्ययान्तानां भावार्थे विहितानां प्रत्ययानां विषये एतद् भवति। तत्रापि त्वा इति तुमुन् इति द्वयोः प्रत्ययोः विषये एतत् न भवति, तत्र निषेधः अस्ति। तद्वयम् अनन्तरं पश्यामः। कर्तुः कर्मणि च षष्ठी स्यात् इति। नुल् नुल् प्रत्ययः, नुल् इत्यस्य अक इति आदेशः भवति। तृजन्तानां योगे कर्मणि षष्ठी स्यात् इति तत्र स्मरणं कर्तुं सुकरमस्ति इति आचार्यस्य मतम्। केषाञ्चन कृतन्तानां योगे न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति अग्रे एकं सूत्रं भवति। तेन सूत्रेण तस्य निषेधः अस्ति, तस्मात् न भवति। केषाञ्चित् तु स्थायी पिब दद इत्यादीनां कर्त्रा वा कर्मणा वा सह प्रयोगस्यैव वैरल्यात् प्रायः इत्युक्तं। तत् त्यजतु इदानीं, तद् अग्रे वयं तत्र विशिष्टं प्रत्येकं सूत्रं पश्यामः, तत्र अवगन्तुं शक्यते। केवलम् उदाहरणस्य समन्वयं पश्यामः इतः। पश्यतु, अत्र कृष्णस्य गमनम् इति अस्ति। कृष्णस्य गमनम् इत्यत्र गमनाश्रयः अस्ति। तत्र कृष्णः गमधातु, गमधातोः गमनव्यापारः इति अर्थः। तत्र गमधातोः व्यापाराश्रयः कृष्णः। गमनाश्रयत्वात् कृष्णः अत्र कर्ता भवति। कृष्णस्य गमनम् इत्यत्र कृष्णः कर्ता। गमनम् इति शब्दः अस्ति। गमनम् इति कथं भवति? गमनमिति गमधातु, गमधातोः ल्युट् प्रत्ययः, भावे ल्युट्, भावार्थे ल्युट् प्रत्ययः भवति। ल्युट् प्रत्ययः भवति चेत् ल्युट् प्रत्ययस्य स्थाने अन आदेशः भवति। गमधातु, गमधातोः ल्युट् प्रत्ययः कृत् प्रत्ययः, तस्य स्थाने युवोरनाकौ इति सूत्रेण अन इति आदेशः भवति। तर्हि गम अन गमनम् इति शब्दस्य व्युत्पत्तिः भवति एव। तस्मात् तद्योगे कर्तरि षष्ठी इति भवति। अर्थात् अत्र गमनम् इति कृतन्तशब्दः, कृष्णः कर्ता। वस्तुतः कर्तुरीप्सितः न वस्तुतः कर्तृकरणयोः तृतीया इति सूत्रेण वस्तुतः अत्र कृष्णशब्दात् तृतीया कथनीया, तृतीया भवितव्या अस्ति। किमर्थम्? अत्र कर्ता अनभिहितमस्ति। कर्ता अत्र अभिहितं नास्ति, अनभिहितमस्ति। अनभिहितमस्ति इति कृत्वा भावार्थकः अस्ति खलु, भावार्थकप्रत्ययः। तस्मात् कर्ता तु अभिहितं नास्ति। अभिहितं नास्ति इति कृत्वा वस्तुतः तत्र किं भवितुम् अर्हति? तत्र कर्तृकरणयोः तृतीया इति सूत्रेण तत्र तृतीया विभक्ति भवितुम् अर्हति। परन्तु अत्र कृद्योगः अस्ति, कृतन्तप्रत्ययेन सह योगः अस्ति इति कृत्वा तत्र किं भवति? कृष्णशब्दात् तृतीया विभक्ति न भवति, कृष्णशब्दात् षष्ठी विभक्ति भवति कर्तृकर्मणोः कृति इति सूत्रेण इति तत्र नियमः। तस्मात् किं भवति? कृष्णस्य गमनम् इति प्रयोगः भवति।
अन्यथा कृष्णेन गमनम् इति भवितुमर्हति। अन्यथा तु कृष्णेन गमनम् इति, कारणं कर्ता अनभिहितः, अनभिहिते कर्तरि तृतीया स्यात्, तर्हि तत्र तृतीया भवितुमर्हति, परन्तु तन्न भवति। अत्र कर्तृकर्मणोः कृति इति सूत्रेण अत्र षष्ठी विभक्ति भवति। षष्ठी विभक्ति भवति चेत् तत्र किं भवति, तत्र कृष्णस्य गमनम् इति तद्योगे कर्तरि षष्ठी। अन्यथा पश्यतु, एवं भवितुम् अर्हति, कर्तृकर्णयोस्तृतीया इति तृतीया प्रवर्तेत, कृष्णेन गमनम् इति तत्र भवितुम् अर्हति। इति एकम् उदाहरणम्। एतत् कर्तरि षष्ठी, कर्तृकर्मणोः कृति इत्यत्र कृद्योगे कर्तरि कर्मणि षष्ठी इति उक्तं। तर्हि एतत् कर्तरि षष्ठी इत्यस्य उदाहरणम्। अपरम् उदाहरणम् एतस्मिन् विषये भवतां पुस्तके अस्ति, कृष्णस्य कृतिः इति उदाहरणमस्ति। तत्र कृष्णस्य कृतिः इति अत्र पश्यतु, उदाहरणं पश्यतु, कर्तरि षष्ठी इत्यस्य उदाहरणं कृष्णस्य कृति इति अस्ति। कृष्णस्य कृति इत्यत्र किं भवति, एकक्षणं, कृष्णस्य कृति इत्यत्र कृ धातुः अस्ति, तिन् प्रत्ययः अस्ति। कृष्णस्य तत्र एवमस्ति, तस्मात् कृ धातोः तिन् प्रत्यये कृति इति शब्दः व्युत्पद्यते। तत्र स्त्रियां तिन् इति सूत्रमस्ति। स्त्रियां तिन् इति सूत्रेण तत्र किं भवितुमर्हति, तत्र कृति इति शब्दः, तत्रापि कृत्योगः अस्ति। कृत्योगः भवति चेत् अत्रापि एवमेवं भवति। एकक्षणं, तत्र कृष्णस्य गमनम् इति अस्ति। तत्र एकवारं पश्यामः वयं, कृष्णस्य इति भवति, अनन्तरं कृतिः इति भवति। पश्यतु, अत्रापि एवमेव अस्ति। कृति इति कथं भवति, कृति इति कृ धातु अस्ति, तस्मात् कः प्रत्ययः, तिन् प्रत्ययः, तिन् प्रत्ययान्तः शब्दः इति ज्ञातव्यम् अस्माभिः। तर्हि अयं कृद्योगः। तर्हि कृष्णः अत्र कर्ता अस्ति। कृष्णस्य कृतिः इत्युक्ते कः अर्थः, कृष्णस्य रचना। यथा यथा तत्र जगत् अस्ति, जगत् अस्ति कृष्णस्य कृतिः इति, विश्वं कृष्णस्य कृतिः इति तत्र तस्मिन् अर्थे प्रयुज्यते। तत्र कृष्णस्य कृतिः इति कृष्णस्य रचना इत्यर्थः। तर्हि अत्र तिन् प्रत्ययः, तर्हि कृदन्तशब्दः, कृदन्तशब्द अत्र वस्तुतः कृ धातु, तत्र कृ धातोः अत्र व्यापाराश्रयः कृष्णः, व्यापाराश्रयः कृष्णः अस्ति इति कृत्वा कृष्णः कर्ता, कर्म अभिहितं नास्ति, अनभिहितमस्ति। तर्हि अनभिहिते कर्तरि तृतीया स्यात्। अत्र कृष्णशब्दः तृतीया भवितुमर्हति, परन्तु तं बाधित्वा कर्तृकर्मणोः कृति इति सूत्रेण तत्र किं भवति, षष्ठी विभक्ति भवति, कृष्णस्य कृतिः इति तत्र प्रयोगः भवति। उदाहरणम् एतत् तत्र अस्ति। द्वितीयम् उदाहरणं कर्मणि षष्ठी इत्यस्य पश्यामः वयं। कर्मणि षष्ठी इत्यत्र पश्यामः, तत्र अत्र उदाहरणं दत्तमस्ति, श्लोकस्य पाठकः इति उदाहरणं दत्तमस्ति, तत् पश्यामः। श्लोकस्य पाठकः इत्यत्र कथं भवति, पाठकः इति शब्दः अस्ति। पाठकः इति शब्दः पठ धातोः नुल् प्रत्ययान्तः शब्दः, नुल् प्रत्ययान्तः शब्दः। तत्र पठनक्रिया अस्ति, पठनक्रियायाः देवदत्तः श्लोकस्य पाठकः। तत्र एवमस्ति, तत्र कर्म अभिहितं नास्ति। पाठकः इत्यत्र कर्म अभिहितं नास्ति। पठ धातु सकर्मकक्रिया, पठ धातु सकर्मकक्रिया अस्ति इति कृत्वा तत्र किं भवति, तत्र अत्र कर्म अभिहितं नास्ति। श्लोकं पठति इति अस्ति खलु, श्लोकस्य पाठकः इत्यत्र पठनक्रियायाः कर्म अस्ति, श्लोकः फलाश्रयः, कर्म अस्ति। कर्म अस्ति चेदपि तत्र किं नास्ति, कर्म अनभिहितमस्ति, अभिहितं नास्ति, कर्म अनभिहितमस्ति। अनभिहितमस्ति इति कृत्वा तत्र कर्मणि द्वितीया इति सूत्रेण श्लोकशब्दात् द्वितीया विभक्ति भवितुमर्हति। फलाश्रयः कर्म, कर्मणि द्वितीया, अनभिहिते कर्मणि द्वितीया स्यात्, अनुक्ते कर्मणि द्वितीया स्यात् इति वयं जानीमः।
तर्हि श्लोकशब्दात् द्वितीया विभक्ति कर्मणि भवितुमर्हति, परन्तु तस्य स्थाने किं भवति? कर्तृकर्मणोः कृति इति सूत्रेण तत्र किं भवति? षष्ठी विभक्ति भवति, श्लोकस्य पाठकः इति। नुल्ल प्रत्ययान्तः शब्दः पाठकः इति नुल् इति कृत् प्रत्ययः, नुल् इत्यत्र वक्बु इति भवति, तस्य स्थाने युवोरनाकौ इति सूत्रेण अक आदेशः भवति, एवं पाठक इति रूपं भवति। पाठक इति कृतन्तशब्दः। तर्हि एवम् एतदपि उदाहरणमस्ति। अत्र स्पष्टः विषयः, श्लोकः इति अत्र अस्मिन् वाक्ये कर्म भवति, पाठकः इति कृतन्तशब्दः, तस्य कृतन्तशब्दस्य योगे कर्मणि अत्र षष्ठी, श्लोकम् इत्यस्य स्थाने श्लोकस्य इति भवति। एवमेवं पश्यतु, अन्यथा किं भवितुमर्हति? कर्मणि द्वितीया इति प्रवर्तेत, श्लोकं पाठकः इति भवितुमर्हति। तथा प्रयोगः नास्ति, कर्मणोः षष्ठी नित्यरूपेण भवति। तर्हि एवं पश्यतु, ओदनस्य पाकः, धनस्य अपहर्ता इत्यादि प्रयोगाः अपि ज्ञेयाः इति। एतादृशप्रयोगाः अपि ज्ञातव्याः। ओदनस्य पाकः, अत्र ओदनस्य पाकः इत्यत्र पश्यतु, ओदनमिति कर्म अस्ति तत्र। पाकक्रियां प्रति तत्र ओदनं फलाश्रयः कर्म। तर्हि तत्र कर्मणि द्वितीया भवितुमर्हति, परन्तु तत्र तस्य स्थाने कर्तृकर्मणोः कृति इति सूत्रेण तत्र षष्ठी विभक्ति ओदनस्य पाकः। धनस्य अपहर्ता, अपहरणक्रियां प्रति धनं तु कर्म अस्ति, अपहरणक्रियां प्रति धनं तु फलाश्रयः तत्र कर्म। अनुक्ते कर्मणि द्वितीया भवितुमर्हति, तत्र अपहर्ता इत्यनेन, परन्तु अपहर्ता इति कृतन्तशब्दयोगेन तत्रापि षष्ठी विभक्ति भवति। एवं धनस्य अपहर्ता इति प्रयोगः भवति। ओदनस्य पाकः, धनस्य अपहर्ता इत्यादि तत्र प्रयोगाः भवन्ति इति अस्माभिः ज्ञातम्। अस्तु, तत्र वयम् अग्रे गच्छामः। इदानीम् अस्माकं तत्र एवम् अपरम् उदाहरणमस्ति। तत्र पश्यतु, जगतः कर्ता कृष्णः इति कर्मणि अपरम् उदाहरणम् अस्ति। जगतः कर्ता कृष्णः इति उदाहरणं। तत्र पश्यतु, कर्ता इति शब्दः, कर्ता इति कथं भवति रूपं? कृधातोः तृच् प्रत्ययः, कृधातु डोल् तृचौ इति तृच् प्रत्ययः भवति, तृच् प्रत्ययान्तः शब्दः। तर्हि तत्र किं भवति? कर्ता इति, तत्र एवं शब्दः भवति, कर्ता इति। जगतः कर्ता इति अस्ति। तत्र एवमस्ति, कृदन्तशब्दः एषः, कृदन्तशब्दः एषः इति कृत्वा तत्र तत्रापि एवमस्ति, जगतः कर्ता कृष्णः। तत्र कर्ता इति अस्ति, कर्तरि तत्र नुल् प्रत्ययः, कर्ता उक्तः तत्र कर्तर्थे प्रत्ययः अस्ति खलु, तत्र तृच् प्रत्ययः अस्ति, तृच् प्रत्ययः कर्तरि विहितः प्रत्ययः, रैट्? भवन्तः कृत्प्रत्ययाः ये भवन्ति, कृत्प्रत्ययाः भिन्न अर्थेषु विहिताः भवन्ति। सामान्यतः कर्तृर्थे भवति, कर्मार्थे भवति, भावार्थे भवति इति त्रयं तु निश्चितमेव अस्ति, परन्तु तथा एव भवितव्यम् इति नियमः नास्ति। कुत्रचित् अन्येषु अर्थेषु अपि तत्र अस्ति, कृत्यल्युटो बहुलम् इति नियमः अस्ति। कुत्रचित् अन्य अर्थेषु अपि तत्र कृत्प्रत्ययानां प्रयोगः अस्ति। यदा तत्र स्नाति अनेन इति स्नानीयं चूर्णम् इत्यादि उदाहरणानि तत्र दत्तमस्ति। दानीयः विप्रः इत्यादि उदाहरणानि भवन्तः सिद्धान्तकौमुद्यां दृष्टपूर्वाणि स्युः। तत्र एवमस्ति, अत्र कर्ता इति शब्दः, कर्ता इति तृच् प्रत्ययः कर्तरि विहितः प्रत्ययः, इत्युक्ते कर्ता अत्र उक्तः अस्ति, कृष्णः। तस्मात् तत्र
अभिहिते तु प्रथमा एव। तत्र तेन कारणेन किं भवति, अभिहिते तु प्रथमा एव इति नियमानुसारं कृष्णशब्दात् पुनः तृतीया विभक्ति न भवति, कृष्णः इत्येव भवति। किमर्थं, तत्र कर्ता इत्यत्र तत्र कर्तृकारकं तु उक्तमस्ति। कर्तृकारकम् उक्तं चेत् वयं जानीमः कर्तृकारके उक्ते सति प्रथमा, यथा अनुक्ते तृतीया, उक्ते प्रथमा इति। तर्हि कृष्णः कर्ता। इदानीं कस्य कर्ता इति विषयः। जगतः कर्ता। वस्तुतः कृ धातु, तत्र कृ व्यापारः, तस्य फलाश्रयः अस्ति जगत्, तस्य फलाश्रयः अस्ति जगत्। तर्हि फलाश्रयः कर्म, फलाश्रयः कर्म भवति। फलाश्रयः कर्म भवति चेत् तत्र जगत् शब्दात् वस्तुतः किं भवितुमर्हति, जगत् शब्दात् किं भवितुमर्हति, तत्र फलाश्रयः कर्म अस्ति खलु। कर्मणि द्वितीया, द्वितीया तु अनुक्ता अस्ति, द्वितीया तु अनुक्ता अस्ति। तर्हि अनुक्ता अनुक्ते कर्मणि द्वितीया स्यात् इति जगत् शब्दात् द्वितीया विभक्ति भवितुम् अर्हति। परन्तु अत्र अनेन नियमेन कर्तृकर्मणोः कृति इति सूत्रेण तत्र किं भवति, जगत् शब्दात् द्वितीया विभक्ति न भवति, तस्मिन् स्थाने षष्ठी विभक्तिः भवति इति। कृष्णः कर्ता जगतः इति भवति। जगतः कर्ता कृष्णः इति प्रयोगः भवति, इति प्रयोगः भवति। इदानीम् अत्र जगतः इति षष्ठी विभक्ति, कर्तृकर्मणोः कृति इति कर्मणि षष्ठी अस्ति। अत्र कृष्णस्य कृतिः इत्यत्र कर्तरि षष्ठी अस्ति इति विषयः एवम् अस्ति। तत्र इदानीं पश्यामः, एतत् इदानीम् एवमस्ति। अस्मिन् वाक्ये प्रथमवाक्ये कर्तरि षष्ठी अस्ति, अनन्तरं द्वितीये वाक्ये तत्र किमस्ति, कर्मणि षष्ठी अस्ति इति अस्ति। तत्र इदानीम् अपरः एकः प्रश्नः तत्र एवमस्ति, यदि एकस्मिन्, यथा वयं द्विकर्मकधातवः अपि वयं पठितवन्तः, तत्र द्विकर्मकधातवः भवन्ति, अर्थात् तत्र कर्मद्वयं भवति। यदा एवमस्ति, इदानीम् अत्र एकः विषयः पश्यतु। एकः कृतन्तप्रयोगः। एकः सृग्णदेशं प्रति अश्वं नयति, सृग्णदेशं प्रति अश्वं नयति। तत्र एकः नियमः अस्ति। तत्र नी धातोः प्रयोगे किं भवति, वयं जानीमः। तत्र नी धातोः प्रयोगे वयं जानीमः कथमस्ति, अगथितकर्म स्मरति खलु। ग्रामम् अजां नयति, ग्रामम् अजां नयति। देवदत्तः गाम् अजां ग्रामं नयति इति वदतु। तत्र कथमस्ति तस्य वाक्यं, तत्र ग्रामं किमस्ति, ग्रामं वस्तुतः अधिकरणमस्ति, परन्तु तत्र किं भवति, अकथितम् इति कृत्वा तत्र अकथितं च इति सूत्रेण तत्र ग्रामः तत्र किं भवति, गौणकर्म भवति। अश्वं नयति, अश्वं तु मुख्यकर्म भवति, प्रधानकर्म भवति। तर्हि अत्र प्रधानकर्मापि भवति, गुणकर्मापि भवति, कर्तापि भवति सामान्यतः। तर्हि अत्र पश्यतु, एकः कृत्प्रयोगः कृतः, नेता इति अस्ति। नेता इत्युक्ते कथं रूपमस्ति, नेता इत्यस्य क्रियापदस्य कथं तस्य एतद् भवति, कः धातुः अस्ति, नीञ्, नीञ् धातु, नीञ् प्रापणे इति धातुः अस्ति खलु। नीञ् प्रापणे इति धातोः तत्र कः प्रत्ययः, तृच् प्रत्ययः भवति। तृच् प्रत्ययः भवति चेत् नी धातु, नीञ् अस्ति चेदपि यदा प्रयोगावस्थायां नी इति भवति, ततः कः धातुः, कः प्रत्ययः, तृच् प्रत्ययः, तृच् प्रत्ययः इति नेता इति शब्दः।
तर्हि अयं कृदन्तप्रयोगः, कृत्प्रयोगः। तर्हि नेता, इदानीं वयम् एकैकं पश्यामः। नेता इति अस्ति। नेता इत्यत्र इदानीं यः कोऽपि नयति इत्यर्थः। यः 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 किमपि स्वीकृत्य गच्छति। अत्र वयं पश्यामः, सः किं नयति? अश्वं नयति। तत्र किं नयति इति वयं पश्यामः। अश्वं नयति इति चिन्तयतु। तर्हि अश्वं नयति इति नी धातु। नेता इत्यत्र किं भवति? अश्वः अत्र फलाश्रयः। अश्वं नयति खलु नेता। एतत् कृत्प्रत्ययः अस्ति। वयम् एतस्य एकं एवं क्रियापदमपि दद्मः। एतत् कर्तृपदमपि दद्मः। कर्ता प्रथमायां भवति। किमर्थं कर्ता प्रथमायां भवति? तत्र नेता इति तृच् प्रत्ययः कर्तरि, कृत्प्रत्ययः कर्तरि प्रत्ययः अस्ति। तर्हि देवदत्तः नेता। देवदत्तः लेकर जाने वाला, यः नयति सः नेता। किं नयति? देवदत्तः अश्वं नयति, राइट? अश्वं स्वीकृत्य गच्छति। स मुख्यकर्म अस्ति। तत्र कर्तृकर्मणोः कृति इति सूत्रं पूर्वमेव उक्तमस्ति। कर्तृकर्मणोः कृति इति सूत्रेण तत्र किं भवति? अश्वस्य इति तत्र सप्तमी षष्ठी भवति। अश्वस्य तद्वयं जानीमः। किमर्थं? तत्र देवदत्तः अश्वस्य नेता, स्पष्टमस्ति। सः अश्वं नयति, देवदत्तः अश्वं नयति। तत्र नेता इति कृत्प्रयोगः। कृद्योगे तत्र कर्मणि षष्ठी। अश्व नयनक्रियायाः कर्म, नयनक्रियायाः कर्म अश्वमस्ति। नयनक्रियायाः कर्म अश्वः। कर्तृकर्मणोः कृति इति सूत्रेण तत्र अश्वशब्दात् षष्ठी विभक्ति। तावत्पर्यन्तं कापि समस्या नास्ति। परन्तु इदानीम् अत्र एकः गुणकर्म अपि अस्ति। सः कुत्र नयति अश्वम् इत्यत्र अधिकरणार्थे तत्र एकः प्रयोगः। तत्र अत्र एतद् देशं प्रति सः नयति। तस्य नयनस्य देशः अस्ति सृग्नदेशः। सृग्नदेशं प्रति सः नयति। तर्हि अत्र सृग्नदेशः तत्र किं भवति? अगथितकर्म भवति, इत्युक्ते गुणकर्म। अश्वः अत्र मुख्यकर्म। परन्तु यं देशं प्रति यद् अधिकरणं प्रति नयति तस्य किं नास्ति? तत्र अधिकरणविवक्षा नास्ति। तत्र अकथितं च इति सूत्रेण तत्र वस्तुतः अगथितकर्म अथवा सृग्नशब्दः अत्र गुणकर्म अस्ति। तर्हि गुणकर्मणि तत्र नियमः भवति, यदा तत्र षष्ठी भवति वा अथवा द्वितीया भवति वा अथवा षष्ठी द्वितीया अपि भवति वा इति प्रश्नः। गुणकर्मणि कथं नियमः? मुख्यकर्मणि चिन्ता नास्ति। मुख्यकर्मणि स्पष्टं, कारणं तत्र कर्तृकर्मणोः कृति इति सूत्रेण तत्र षष्ठी विभक्ति भवति, तत्र स्पष्टता अस्ति। परन्तु गुणकर्मणि संशयः अस्ति। अर्थात् तत्र त्रिधा भवितुम् अर्हति। गुणकर्मणि षष्ठी भवति, अन्यथा गुणकर्मणि षष्ठी न भवति चेत् द्वितीया भवति, अन्यथा षष्ठी अपि भवति द्वितीया अपि भवति इति त्रिषु विकल्पेषु तत्र कथं करणीयम् इत्युक्ते तत्र आचार्यः वार्तिककारस्य तत्र वार्तिकं गुणकर्मणि वा इष्यते इति। गुणकर्मणि वा इष्यते अर्थात् गुणकर्मणि तत्र किं भवति? षष्ठी इति अनुवर्तते। अत्र गुणकर्मणि तत्र किं भवति? कृतन्त द्विकर्मकधातुयोगे अप्रधानकर्मणि षष्ठी विकल्प इष्यते इत्यर्थः। सूत्रार्थं पश्यतु। कृतन्त द्विकर्मकधातुयोगे, अत्र नी इति द्विकर्मकधातु। कृतन्त द्विकर्मकधातुयोगे कथं नियमः? अप्रधानकर्मणि। तदेव सूत्रे गुणकर्मणि इति उक्तं वार्तिके। गुणकर्मणि इत्युक्ते अप्रधानकर्मणि इत्यर्थः। गुणकर्मणि इत्युक्ते अप्रधानकर्मणि इत्यर्थः। गुणकर्म अप्रधानकर्म। गुणकर्मणि अप्रधानकर्मणि षष्ठी विकल्प एव भवति। षष्ठी विकल्पः इष्यते इत्यर्थः।
षष्ठीविकल्प इष्यते इत्यर्थः। तर्हि तत्र इदानीं स्पष्टता जाता। अर्थात् तत्र किं भवति इत्युक्ते तत्र यत्र गुणकर्म भवति द्विकर्मकधातूनां प्रयोगः, द्विकर्मकधातूनां प्रयोगः यत्र भवति तदनन्तरं तत्र यः गुणकर्म भवति तस्मात् विकल्पेन षष्ठी भवति इति नियमः। इत्युक्ते विकल्पेन षष्ठी भवति इत्युक्ते तत्र किं भवति, एवं रूपं भवति। पश्यतु, देवदत्तः अश्वस्य सृघ्नस्य नेता इति एकः प्रयोगः भवति। अपरः प्रयोगः किं भवति, यदा अत्र द्वितीया विभक्तिरपि भवितुमर्हति। कथं रूपं भवति, देवदत्तः अश्वस्य सृघ्नं नेता इति। एतदुभयमपि शुद्धमस्ति, अर्थात् उभयतापि तत्र भवितुमर्हति। कथं, देवदत्तः अश्वस्य सृघ्नस्य, सृघ्नस्य इति विकल्पेन षष्ठी, गुणकर्मणि वा इष्यते इति विकल्पेन षष्ठी, सृघ्नस्य नेता इति एकं वाक्यं। यदि षष्ठी विकल्पः नास्ति, षष्ठी नास्ति, तर्हि किं भवति, द्वितीया विभक्ति भवति। तर्हि देवदत्तः अश्वस्य सृघ्नं नेता इति, सृघ्नम् इति एकदेशस्य नाम अस्ति, देशवाचकशब्दः। कस्यचित् देशस्य संज्ञा अस्ति, सृघ्नः इति एकः देशः। तर्हि देवदत्तः यदि षष्ठी विभक्ति भवति चेत् अश्वस्य सृघ्नस्य नेता, षष्ठी विकल्पः द्वितीया भवति चेत् देवदत्तः अश्वस्य सृघ्नं नेता इति गुणकर्मणि विकल्पेन इष्यते इति तत्र नियमः। एतद् बहु महत्त्वपूर्णविषयः अस्ति, तत् पश्यतु भवन्तः। अत्र इदानीं तत्र नेता अकथितं च इत्यत्र ग्राममचां नयति इत्युदाहरणे अजा प्रधानं कर्म, ग्रामस्तु गुणकर्मेति प्रपञ्चितं प्राक्, पूर्वं विवृतमस्ति। तत्सर्वं कुत्र अकथितं च इति सूत्रसन्दर्भे एतत् सर्वम् अस्माभिः पठितमस्ति। तद्रीत्या अत्र अश्वः प्रधानकर्म, सृघ्नस्तु गुणकर्मेति ज्ञेयम् इत्यर्थः। अर्थात् अस्मिन् वाक्ये अश्वः प्रधानकर्म, सृघ्नः तु गुणकर्म इति ज्ञेयं स्यादेतत् कृति इति व्यर्थम्। अस्तु, तत्र तावत् वयम् अग्रे न गच्छामः, तत् अग्रे तत् त्यजामः तावत्। इदानीं वयम् अत्र पश्यामः, एकक्षणं। तर्हि नेता अश्वस्य सृघ्नस्य सृघ्नं वा इति तत्र प्रयोगः इति एतावत् उक्तं। तत्र एवम् अस्ति, एकदलप्रयोजनं प्रतिपादयति। कृति इति किम् इति प्रश्नः। कृति इति किम्, अर्थात् सूत्रे कृतिशब्दस्य प्रयोगेण कः लाभः इति प्रश्नः अस्ति। पदकृत्यं दर्शयति। तत्र कृतिशब्दस्य योगेन तत्र किं ज्ञातव्यं, कृतियोगे इति किमर्थम् उक्तम् इत्युक्ते तद्धिते माभूत् इति। तद्धितप्रत्यये परे एतत् न भवेत् इति दर्शयितुं तत्र किम् उक्तं, कृति इति भवति। तद्धिते माभूत् इति कृतं कृति इति किमर्थम् इति प्रश्नः तु भवितुमर्हति। कृति तद्धिते माभूत् इति किमर्थम् इति, कृति इति किमर्थम् अत्र इति, तस्य कारणमस्ति। कुत्रचित् कृतन्तशब्दः ततः पुनः तद्धितप्रत्ययः अपि भवति। तर्हि तादृशसन्दर्भे न भवेत् इति दर्शयितुम् आचार्यः कृतिशब्दस्य प्रयोगं कृतवान्। यदा उदाहरणाय तत्र पश्यतु, कृतपूर्वी कटम् इति एकं वाक्यम्। तत्र आचार्यः वस्तुतः एवमपि वक्तुं शक्यमासीत्, तद्धितपर्यन्तं किमर्थम् आचार्यः तत्र गच्छति, तिङन्तशब्दे न भवति इति न उक्तं। तत्रापि एवमस्ति, प्रत्युदाहरणेपि तिङन्ते न भवेत् इति न उक्त्वा
तद्धिते मा भूत् इति उक्तवान्। तत् किमर्थं? तद्धितपर्यन्तम् अनुधावनं किमर्थम् अत्र? कृति इति प्रयोगे एवं वक्तुं शक्यं, तद्धिते कृत कुत्र मास्तु इति, तिङन्ते मास्तु इति कृति इति प्रयोगः इति वक्तुं शक्यं। परन्तु आचार्यः तथा न उच्यते, तत्तु न भवति इति स्पष्टमस्ति। तत्र कृति इति अनेनैव तत् सिद्धं भवति, तिङन्ते तु न भवति इति। तर्हि पुनः तद्धितपर्यन्तं किमर्थं गतवान् इत्युक्ते तत्र एक जिज्ञासा अस्ति। तत्र किं कारणम् इत्युक्ते धातवः वस्तुतः वयं जानीमः धातोः द्विप्रकारकाः प्रत्ययाः भवन्ति। किं किं भवति? एकः प्रत्ययः भवति कृत्, अपरः प्रत्ययः भवति तिङ् इति। धातोः अधिकारे द्विविध प्रत्ययाः भवन्ति। के प्रत्ययाः? तिङ् प्रत्ययाः भवन्ति, कृत् प्रत्ययाः भवन्ति। धातोः इति अधिकारं वयं जानीमः। तिङ् प्रत्ययानां प्रयोगे तत्र कथं भवति? लादेशः भवति। तत्र लादेशरूपेण तिङ् प्रत्ययाः तत्र भवन्ति। तत्र तत्र किं भवति इत्युक्ते तत्र कथं कटं करोति इति उदाहरणं। कटं करोति इति भवति। तत्र कटं करोति इत्यत्र कृ धातोः लट् लकारः भवति। लट् लकारस्य स्थाने किं भवति? लट् लकारस्य स्थाने तत्र तिङ् आदेशः भवति। रैट्? तर्हि तत्र ला अस्ति, लादेशः अस्ति। लादेशस्य लादेशयोगे तत्र किं न भवति? कृत् तत्र कृत् कर्मणि कर्तरि कर्मणि षष्ठी न भवति इति अग्रे आचार्यः न लोकाव्यनिष्ठा खलर्थतॄणाम् इति सूत्रे लकारस्य निषेधः कृतः अस्ति। अर्थात् लकारे परे तत्र किं न भवति? कर्तृकर्मणोः षष्ठी न भवति। लादेशः यत्र यत्र भवति, लादेशे तत्र ललोकं निष्ठा खलर्थतॄणाम् इत्यत्र लादेशानां तत्र किं न भवति? षष्ठी न भवति कर्तृकर्मणोः योगे। तर्हि तत्र तिङ् प्रत्ययः इति लादेशः इति कृत्वा तत्तु तत्र किं भवति? तत्र निषिद्धमस्ति एव। तेन कारणेन अत्र तिङन्तयोगे न इति वक्तव्यं नास्ति। किं? तस्मादेव आचार्यः कृति किम् इत्यत्र साक्षात् तद्धिते मा भूत् इति उक्तवान्। साक्षात् तद्धिते मा भूत् इति उक्तवान्। तिङन्ते न इति न उक्तवान्। अत्र तिङन्ते न, तिङि न अथवा तिङि मा भूत् इति कृत्वा न इति न उक्तं। किमर्थं? तत्तु लोकाव्यनिष्ठा खलर्थतॄणाम् इति सूत्रेण वयं प्राप्तुं शक्नुमः। तत् अत्र आचार्यः साक्षात् तद्धितशब्दस्य प्रयोगं कृतवान्। तद्धिते मा भूत् इति। तत्र कथं भवति इति तत्र पुनः प्रश्नः एषः अस्ति। कृति इत्यस्य ग्रहणेन तत्र कः लाभः इत्युक्ते तत्र प्रत्युदाहरणं दर्शितं। कृतपूर्वी कटं कटम् इति अस्ति। तस्य शब्दस्य व्युत्पत्तिः एवमस्ति। कृतपूर्वी कटम् इत्यस्य व्युत्पत्तिं वयं पश्यामः चेत् तत्र कृ धातु अस्ति। कृ धातोः प्रथमं तत्र किं भवति? कृत् प्रत्ययः तप् प्रत्ययः। तर्हि कृत् प्रत्ययः एवं कृत इति शब्दस्य निष्पत्तिः भवति। कृत इति भवति। रैट्? कृतशब्दात् इति तस्मात् कृतम् इति नपुंसकलिङ्गे कृतम् इति शब्दस्य व्युत्पत्तिः भवति। तर्हि कृतम् इति शब्दात् कृतं तत्र पूर्वम् इति क्रियाविशेषणं पूर्वं कृतम् इति भवति। कृतं पूर्वम् अनेन कथं भवति? कृतं पूर्वम् अनेन इति विग्रहवाक्यम्। अनेन इति विग्रहवाक्ये कृतं पूर्वम् अनेन इति तत्र एवमस्ति। सहसुपा इति तत्र समासः भवति। सहसुपा इति समासः भवति। तदनन्तरं प्रातिपदिकसंज्ञा भवति। तत्र कृतं पूर्वम् अनेन इत्यस्मात् केन समासः भवति? सहसुपा इति समासः भवति। समासोत्तरं तत्र किं भवति? प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञा भूत्वा तत्र किं भवति? सुबोधातु प्रातिपदिकयोः इति सूत्रेण तत्र
कृतशब्दस्य सुप्रत्ययस्य लोपः, पूर्वशब्दस्य सुप्रत्ययस्य लोपः, एवं कृत्वा तत्र किं भवति? कृतपूर्व इति शब्दः व्युत्पद्यते। किं व्युत्पद्यते? समासिकं रूपमस्ति कृतपूर्व इति शब्दः निष्पद्यते। कृतपूर्वशब्दः। कृतपूर्वशब्दात् इदानीं पश्यतु, अत्र कृत कृतयोगः जातः, कृतमिति कृतन्तशब्दः, तेन सह अपरः शब्दः युक्तः कृतपूर्व इति अभवत्। कृतपूर्वम् कृतपूर्व अनेन इति तत्र सपूर्वाच्च इति एकं सूत्रं, सपूर्वाच्च इति सूत्रेण तत्र किं भवति? इनि प्रत्ययः भवति। कृतपूर्वशब्दः, कृतपूर्वशब्दात् सपूर्वाच्च इति एकं सूत्रं, तेन सूत्रेण तत्र कः प्रत्ययः भवति? इनि प्रत्ययः भवति। इनि प्रत्ययः भवति। इनि प्रत्ययः भवति चेत् किं रूपं भवति? तस्मात् तद्धितरूपं भवति, प्रातिपदिकं भवति कृत पूर्विन्, कृतपूर्विन् इति शब्दः निष्पद्यते। कः शब्दः? कृतपूर्विन् इति इनि प्रत्ययान्तः शब्दः। तर्हि अत्र किं भवति? कृतपूर्विन् इति शब्दः तस्मात् शब्दात् तत्र प्रथमा एकवचने तत्र कृतपूर्वी इति शब्दः भवति। कृतपूर्वी कटम् इति तत्र अस्ति। कृतपूर्वी कटम् इति एवं तस्य शब्दस्य व्युत्पत्तिः अस्ति इति एतद् अस्माभिः प्रथमं ज्ञातव्यम्। अर्थात् कृधातु, कृधातोः क्तप्रत्ययः कृतं, कृतं पूर्वमनेन इति विग्रहवाक्ये कृतपूर्व, तस्मात् कर्तृस्ते तत्र तद्धितप्रत्ययः इनि प्रत्ययः। तर्हि कृतपूर्विन् इति अयं शब्दः तद्धितान्तशब्दः। इदानीं कृतपूर्वी इति तद्धितान्तशब्दः। इदानीम् अत्र कृतपूर्वी कटम् इत्यत्र भवन्तः पश्यन्तु, कृतपूर्वी कटम् इत्यत्र कटशब्दात्, कटमिति कृतशब्दस्य कर्म अस्ति, कृ इति व्यापारस्य कर्म अस्ति कटम्। कृ इति धातु, तस्य फलाश्रयः अस्ति कटम्, कटः। तत्र किम् अस्ति? कृतपूर्वी कटम् इत्यत्र फलाश्रयः कर्म अस्ति, तत्र कृद्योगः अपि अस्ति, तद्धितयोगः अपि अस्ति। अत्र द्वयमपि अस्ति खलु, कृद्योगः अपि अस्ति, कृत इति तप्रत्ययान्तशब्दः कृत, परन्तु तेन सह पूर्वशब्दः युक्तः इनि प्रत्ययान्तः जातः, तर्हि सः शब्दः इदानीं तद्धितशब्दः जातः। तर्हि अत्र कन्फ्यूस् भवितुम् अर्हति। कृत इति भागं स्वीकृत्य तत्र कर्तृकर्मणोः कृति इति षष्ठी भवितुम् अर्हति वा? अथवा कृतपूर्विन् इति तद्धितयोगे षष्ठी भवितुम् अर्हति वा इति संशयः अस्ति। अत्र कृत अस्ति खलु, कृत इति अस्ति, कारणं तप्रत्ययान्तः शब्दः। तर्हि अस्मिन् विषये आचार्यः कथयति, तस्मादेव सूत्रे कृति इत्यस्य प्रयोजनं किमस्ति? तद्धिते मा भूत्। यत्र तद्धितप्रत्ययः भवति तत्र किं न भवति? कर्तृकर्मणोः कृति इति सूत्रेण षष्ठी न भवति। कृति इति योगः तदर्थम् इति कृच्छब्दयोगेन, कृच्छब्दयोगेन अत्र कृति इत्यनेन किं भवति? अत्र तद्धिते मा भूत्। यदि कुत्रचित् कृतन्तशब्दः भवति, परन्तु तस्मात् पुनः तद्धितप्रत्ययः भवति, अनन्तरं तद्धितरूपेण यदि तस्य परिवर्तनं भवति, तद्धितरूपेण तस्य प्रयोगः भवति, तादृशस्थाने कर्तृकर्मणोः कृति इति सूत्रेण तत्र षष्ठी विभक्ति मा भूत् इति कृत्वा सूत्रे कृति इति शब्दस्य प्रयोगं कृतवान् आचार्यः। तस्मात् अत्र पश्यतु, कृतपूर्वी कटम् इत्यत्र कर्म अनभिहितमस्ति, अनुक्तमस्ति, परन्तु तत्र कर्तृकर्मणोः कृति इति षष्ठी नास्ति। अत्र कर्मणि द्वितीया इति
द्वितीया विभक्ति अस्ति। किमर्थं? तद्धिते मा भूत्। तद्धित तद्धित प्रकरण तद्धित प्रत्ययः यदि भवति तत्र अस्य सूत्रस्य प्रवृत्ति न भवति। कर्तृकर्मणोः कृति इति न भवति इति दर्शयितुं सूत्रं तत्र किमस्ति? कृति इति शब्दस्य प्रयोगः सूत्रे इति। कृति शब्दस्य पदकृत्यम् आचार्यः एवं प्रतिपादयति। कृतपूर्वी कटम् इति विषयः अवगतः इति मन्ये। इदानीं वयम् अग्रे गन्तुं शक्नुमः इति अहं चिन्तयामि। कर्तृकर्मणोः कृति कृद्योगे कर्तरि कर्मणि च षष्ठी स्यात्। कृष्णस्य कृतिः जगत्, अत्र कर्तरि षष्ठी, जगतः कर्ता कृष्णः, जगत् कर्म, अत्र कर्मणि षष्ठी, गुणकर्मणि वा इष्यते, नेता अश्वस्य, सृग्नस्य इति षष्ठी विभक्तौ, यदि षष्ट्यभावे द्वितीया विभक्तौ सृग्नं वा, कृति किं? तद्धिते मा भूत् इति। एतावत् कर्तृकर्मणोः कृति इति एतत् सूत्रं बहु मुख्यं सूत्रं। षष्ठी प्रकरणे अत्यन्तं महत्त्वपूर्णं सूत्रम्, अत्यन्तं महत्त्वपूर्णः नियमः। अत्र वाक्यप्रयोगेषु सामान्यतः तत्र भ्रमः भवितुमर्हति, अनन्तरं तत्र स्खालित्यानि अपि भवितुमर्हन्ति। तर्हि तदा एतस्य सूत्रस्य स्मरणं कर्तव्यम्। अग्रे गच्छामः। अग्रिमं सूत्रम् इदानीम् अस्माकं चर्चा एवमस्ति। एकस्मिन् वाक्ये कर्तरि षष्ठी भवति कृद्योगे, अथवा कर्मणि षष्ठी भवति कृद्योगे इति। अत्र एवमस्ति। इदानीं प्रश्नः एषः अस्ति, यदि कृद्योगः अस्ति तत्र, अनन्तरं तत् कर्तरि अनन्तरं कर्मणि उभयत्रापि यदि भवति इति चिन्तयतु। कृद्योगः उभयोरपि प्राप्तिः भवति। अर्थात् तत्र नियमानुसारं तत्र कस्य कस्य कर्तरि अपि षष्ठी भवितुमर्हति एकस्मिन् वाक्ये, कर्मणि अपि भवितुमर्हति। तदेव उभयप्राप्तिः इति उच्यते। उभयप्राप्तौ इति उक्तम्। उभयोः इति कर्तृकर्मणोः उभयोः प्राप्तिः यस्मिन् सः। उभयोः इत्यर्थः कर्तृकर्मणोः इत्यर्थः। उभयोः इत्यस्य कर्तृकर्मणोः इत्यर्थः। उभयोः कर्तृकर्मणोः प्राप्तिः यस्मिन् इति। तत्र किम् अस्ति? उभयप्राप्तिः तस्मिन् इति। उभयप्राप्तौ इति सप्तम्यन्तं पदम्। कर्मणि इति सप्तमी। सूत्रादेव स्पष्टमस्ति। किमस्ति? यत्र सन्दर्भानुसारं कर्तरि अपि षष्ठी भवितुमर्हति, कर्मणि अपि षष्ठी भवितुमर्हति चेत् उभयोः षष्ठी न भवति। तत्र केवलं कर्मणि षष्ठी भवति। कर्मणि षष्ठी भवति, कर्तरि न भवति। कर्तरि तृतीया भवति इति तत्र नियमः। तदेव उभयप्राप्तौ इति। उभयोः प्राप्तौ यस्मिन् कृति, तत्र कर्मण्येव षष्ठी स्यात्। तत्र एवमस्ति। तत्र पश्यतु, एकवारं वयम् एतद् उदाहरणम् अत्र पश्यामः, तदनन्तरं वयम् अस्माकं पुस्तके प्रतिपादितं वाक्यं पश्यामः। अत्र एकं वाक्यं दत्तम्। साधु खलु पयसः पानं बालकेन इति एकं वाक्यं। किमस्ति? साधु खलु पयसः पानं तत्र केन? बालकेन इति तत्र अस्ति एकं वाक्यं। तत्र एवमस्ति।
किमस्ति तत्र वाक्यमिति पश्यामः। तत्र एतस्य विवरणार्थम् उभयप्राप्तौ कर्मणि इति सूत्रमस्ति। उभयोः प्राप्तिः यस्मिन् कृति तत्र कर्मणि एव षष्ठी स्यात्। सूत्रविवरणं तत्र सूत्रार्थः स्पष्टः। उभयप्राप्तौ इति कर्तृकर्मणोः प्राप्तिः यस्मिन् कृति कृतियोगे भवति तत्र कर्मणि एव षष्ठी स्यात् इति तत्र उक्तम्। पश्यतु, एकस्मिन् वाक्ये कृद्योगे उभयोः अर्थात कर्तृकर्मणोः षष्ठी प्रसक्तौ कर्मणि एव षष्ठी स्यात्, न तु कर्तरि इति नियमार्थमिदं सूत्रम्। तस्मादेव एतस्य सूत्रस्य अर्थे कर्मणि एव इति प्रयोगः आगतः। नियमसूत्रमस्ति। नियमसूत्रमस्ति। नियमसूत्रस्य किं लक्षणमस्ति? नियमसूत्रस्य किं भवति? तत्र नियमनं करोति। किमस्ति नियमसूत्रस्य लक्षणं? पूर्वेण प्राप्तिः अस्ति चेत् पुनरारम्भः नियमार्थः। आम्, तत्र एवमस्ति। यत्र अधिकस्थानेषु प्रवृत्तिः भवति यस्य कस्यापि तत्र नियमयति, न तावत् न भवति, तत्र एवमेवं भवति इति तत्र नियमयति। तर्हि एकस्मिन् वाक्ये कृतयोगे उभयोरपि कर्तृकर्मणोः प्रसक्तौ कर्मणि एव षष्ठी स्यात्, न तु कर्तरि इति तत्र नियमः। तत्र नियमार्थम् इदं सूत्रम् इति उक्तं। तत्र उभयोरपि तत्र भवितुमर्हति, तत्र कर्मणि एव भवति इति। तत्र एवमस्ति। तत्र उदाहरणं पश्यतु। तत्र पयसः पानं बालकेन, अरे न तु इति कथम् आगतम्? एतत् केनापि मुद्रणदोषः, न तु इति तु अत्र न भवति। पयसः पानं बालकेन इत्यत्र तत्र किं भवति? एकक्षणम् तत्र कुत्रचित् लघुमुद्रणदोषः अस्ति। अत्र अस्ति न तु। एकक्षणं वदामि। रैट्। पश्यतु, वाक्यं पठामः। उदाहरणवाक्यं पयसः पानं बालकेन इत्यत्र पानक्रिया अस्ति। पयसः पानम् इति पानम् इति प्रयोगः, पाधातोः पानम् इति। अत्र पानक्रिया अस्ति। पानक्रियाश्रयः बालकः कर्ता, रैट्? एतत् स्पष्टमस्ति। तत्र बालकेन पयसः पानं बालकेन इत्यत्र तत्र कर्तरि प्रयोगः अस्ति। पानम्। पयः अस्मिन् वाक्ये कर्म अस्ति। पयः कर्म अस्ति। पानमिदं, पानम् इति शब्दः, पानम् इति शब्दः कथं तस्य व्युत्पत्ति? पाधातु, पाधातोः ल्युट् प्रत्ययः, ल्युट् प्रत्ययस्य अनादेशे पानम् इति शब्दः। अत्र पश्यतु, अत्र कर्तृकर्मणोः कृति इति सूत्रेण कर्तुः अनन्तरं कर्मणस्य षष्ठी प्राप्ता, रैट्? कारणं कृद्योगः अस्ति। पानम् इति कृतन्तशब्दः, तस्य बालकशब्दस्यापि योगः अस्ति, तत्र कर्ता अस्ति बालकः। पयशब्दः अत्र कर्म अस्ति, तस्यापि योगः अस्ति। इत्युक्ते उभयप्राप्तिः अस्ति। अर्थात् कर्तरि अपि अत्र षष्ठी भवितुम् अर्हति,
कर्मणि अपि षष्ठी भवितुमर्हति। तस्मात् उभयप्राप्ति इति उक्तम् अस्माभिः। उभयप्राप्तिः अस्ति। उभयप्राप्ति नाम किम् इति भवन्तः ज्ञातवन्तः इदानीम्। अर्थात् अस्मिन् वाक्ये पानम् इति कृतन्तशब्दः, तस्य योगः कृद्योगः कर्तृपदेन सह अपि अस्ति, कर्तृकारकेण सह अपि अस्ति, कर्मकारकेण सह अपि अस्ति। बालकः कर्ता, पयः कर्म, उभयत्रापि अनभिहित कर्म अस्ति। कर्ता अनभिहित, उभयत्रापि अनभिहितत्वमपि अस्ति। तर्हि अत्र नियमयति। अत्र कर्तृकर्मणोः कृति इति कर्तुः कर्मणश्च षष्ठी प्राप्ता, अनेन नियम्यते कर्मणः पयसः एव षष्ठी, न तु कर्तुः बालकात्। अत्र बालकात् न भवति, कर्मणि एव षष्ठी भवति। तस्मात् अत्र षष्ठी विभक्ति। अतः पयसः पानं बालकेन इत्यत्र कर्मणः इति पयसः षष्ठी, न तु कर्तुः। तत्र किं भवति, तत्र कर्तृकरणयोः तृतीया इति तृतीया विभक्ति भवति, बालकेन इति भवति, तत्र षष्ठी न भवति इति नियमः। तदेव उभयप्राप्तौ कर्मणि इति नियमः। उभयप्राप्तौ कर्मणि इति नियमेन तत्र किं भवति, यस्मिन् वाक्ये कर्तरि षष्ठी कर्मणि च षष्ठी उभयमपि यदि प्राप्नोति तत्र कर्मणि एव षष्ठी भवति, न तु कर्तुः इति नियमः। अत्र तदेव पयसः पानं बालकेन इत्यत्र कर्मणः पयसः षष्ठी, तस्य पुनः एतस्य न भवति, कर्तुः न भवति इति तस्य आशयः। अत्र पश्यामः। एतदेव अत्र उक्तं। भवन्तः पश्यन्तु, उभयोः प्राप्तिः यस्मिन् कृति तत्र कर्मणि एव षष्ठी भवति। अत्रापि एवमस्ति। आश्चर्यः गवां दोहः अगोपेन इति अस्ति। वस्तुतः गोपः दोहनकार्यं करोति। कदाचित् एवं कश्चन अगोपः, गोपः नास्ति सः दोहनं करोति इति केनापि दृष्टम्। दोहनकार्यं गोपस्य कार्यं, गोपस्य स्थाने अन्यः कोऽपि अगोपः दोहनं करोति इति दृष्टं। तद्दृष्ट्वा कस्यचित् वाक्यमिदं किम्, अरे अरे आश्चर्यः, किम् आश्चर्यः, गवां दोहः अगोपेन इति एकं वाक्यं। गवां दोहः अगोपेन इति वाक्यम्। अस्मिन् वाक्ये कथमस्ति, तत्र कः तत्र कृत्प्रत्ययोगः दोहः। दोहः इति कथं भवति, दोहः इत्यस्य कथं भवति, दुह धातु। दुह धातोः कः प्रत्ययः अस्ति, दुह धातोः अर्थः कः, दुह प्रपूरणे इति धातु। कः प्रत्ययः अत्र भवति, खञ् प्रत्ययः। भावार्थे तत्र खञ् प्रत्ययः, भावार्थे खञ् प्रत्ययः भवति। अत्र एवम् अस्ति खलु, भावार्थे खञ् प्रत्ययः भवति चेत् दुह धातोः खञ् प्रत्यये दोहः इति शब्दः भवति व्युत्पन्नः। पुल्लिङ्गे दोहः इति शब्दः अस्ति। तर्हि अत्र दोहः इति कृतन्तयोगः। इदानीम् अत्र दोहक्रियां प्रति कर्ता कः अस्ति, अगोप इति कर्ता भवति। प्रत्ययं वयं योजयामः। कर्म किमस्ति, गौः कर्म भवति, रैट्। दोहनक्रियायाः व्यापाराश्रयः कर्ता अगोपः, स्पष्टं। दोहनक्रियायाः फलाश्रयः कर्म गौः, एतदपि स्पष्टं। तत्र कर्ता अगोपः, गौः कर्म। तर्हि अत्र नियमः अस्ति, अत्र
अर्थात दोहशब्दस्य प्रयोगेण अत्र प्रातिपदिकमेव दर्शयामि अत्र दोहनक्रियायाः कर्ता अगोपः तत्र दोहनक्रियया कृतियोगे अत्र अकोपशब्दः षष्ठी भवितुमर्हति कृतियोगेन अत्र कर्म गौ तस्मादपि षष्ठी भवितुमर्हति उभयप्राप्तिः अस्ति गोपशब्दात् कर्तरि षष्ठी गोशब्दात् तत्र किं भवति कर्मणि षष्ठी भवितुमर्हति तत्र उभयप्राप्तिः अस्ति तत्र पुनरपि अयं नियमः उभयप्राप्तौ कर्मणि एव षष्ठी भवति इति कर्मणि एव षष्ठी भवति चेत् कर्तरि अत्र षष्ठी न भवति कर्तरि तृतीया भवति चेत् किं भवति अकोपेन इति अभवत् अत्र षष्ठी भवति गौ इति अस्ति बहुवचने तत्र गवाम् दोहः इति भवति षष्ठी बहुवचनं गवां दोहः इति अत्र पश्यतु अत्र अगोपेन इत्यत्र कर्तरि षष्ठी न तत्र तृतीया कर्तृकर्णयोः तृतीया इति सूत्रेण गोशब्दात् अनेन सूत्रेण तत्र कर्मणि एव षष्ठी इति षष्ठी तत्र गवाम् इति षष्ठी बहुवचनम् एवम् अकोपेन गवां दोहः इति उभयप्राप्तौ कर्मणि षष्ठी इत्यस्य इदम् उदाहरणम् एतेन उदाहरणेन सह वयम् अत्र अद्यतनवर्गम् अत्र तिष्ठामः स्त्रीप्रत्ययोरककारयोर्न अयं नियमः इति अत्र अस्ति तद्वयम् अग्रिमे वर्गे श्वः पश्यामः शान्तिमन्त्रेण अलं कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामः मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः